ॐ श्री महालक्ष्मी देव्यै नमः। ॐ श्री महालक्ष्मी देव्यै नमः। एकवीरा विशेषाख्या षष्ठी देवी मनस्विनी। एकवीरा विशेषाख्या षष्ठी देवी मनस्विनी। नैष्कर्म्या निष्कला लोका ज्ञानकर्माधिका गुणा। सबन्ध्वानन्दसन्दोहा व्योमाकारा निरूपिता। गद्यपद्यात्मिका वाणी सर्वालङ्कारसंयुता। ॐ श्री महालक्ष्मी देव्यै नमः। साधुबन्धपदन्यासा सर्वौको घटिकावलिः। षट्कर्मा कर्कशाकारा सर्वकर्मविवर्जिता। आदित्यवर्णा च पर्णा कामिनी वनरूपिणी। ब्रह्माणे ब्रह्मसन्ताना वेदवागीश्वरी शिवा। पुराणन्यायमीमांसा धर्मशास्त्रागमश्रुता। सद्यो वेदवती सर्वा हंसी विद्याधिदेवता। विश्वेश्वरी जगद्धात्री विश्वनिर्माणकारिणी। वैदिकी वेदरूपा च कालिका कालरूपिणी। नारायणी महादेवी सर्वतत्त्वप्रवर्तिनी। हिरण्यवर्णरूपा च हिरण्यपदसम्भवा। कैवल्यपदवी पुण्या कैवल्यज्ञानलक्षिता। ब्रह्मसम्पत्तिरूपं च ब्रह्मसम्पत्तिकारिणी। कैवल्यपदवी पुण्या कैवल्यज्ञानलक्षिता। ब्रह्मसम्पत्तिरूपा च ब्रह्मसम्पत्तिकारिणी। वारुणे वारुणाराध्या सर्वकर्मप्रवर्तिनी। एकाक्षरपरायुक्ता सर्वदारिद्र्यभञ्जने। पाशाङ्कुशान्विता दिव्या वीणाव्याख्याक्षसूत्रभृत्। एकमूर्तिस्त्रयी मूर्तिर्मधुकैटभभञ्जने। साङ्ख्या साङ्ख्यवते ज्वाला ज्वलन्ते कामरूपिणे। जाग्रते सर्वसम्पत्तिसुषुप्ता स्वेष्टदायिने। कपालिने महादंष्ट्रा भ्रुकुटे कुटिलानना। सर्वावासा सुवासा च बृहत्यष्टिश्च शक्वरे। छन्दोगणप्रतिष्ठा च कल्माषी करुणात्मिका। चक्षुष्मते महाघोष खड्गचर्मधरासिनिः। शिल्पवैचित्र्यविद्योता सर्वतो भद्रवासिनी। अचिन्त्यलक्षणाकारा सूत्रभाष्यनिबन्धना। सर्ववेदार्थसम्पत्तिः सर्वशास्त्रार्थमातृका। अकारादिक्षकारान्त सर्ववर्णकृतस्थला। सर्वलक्ष्मी सदानन्दा सारविद्या सदाशिवा। सर्वज्ञा सर्वशक्तिश्च खेचरी रूपगोच्छ्रिता। अणिमादिगुणोपेता पराकाष्ठा परागतिः। हंसयुक्तविमानस्था हंसारूढा शशिप्रभा। भवानी वासनाशक्तिराकृतिस्थाखिलाखिला। तन्त्रहेतुर्विचित्राङ्गी व्योमगङ्गा विनोदिनी। वर्षा च वार्षिका चैव ऋग्यजुस्सामरूपिणी। महानदी नदी पुण्या गण्यपुण्यगुणात्मिका। गुणक्रिया समाधिगतलभ्यार्था श्रोतव्या स्वप्रिया घृणा। नामाक्षरपरा देवी उपसर्गनखाञ्चिता। निपातो रुद्वयी जङ्घा मातृका मन्त्ररूपिणी। आसीना च शयाना च तिष्ठन्ति धावनाधिका। लक्ष्यलक्षणयोगाढ्या ताद्रूप्यगणनाकृतिः। सैकरूपा नैकरूपा सेन्दुरूपा तदाकृतिः। समासतद्धिताकारा विभक्तिवचनात्मिका स्वाहाकारा स्वधाकारा श्रीपत्यर्धाङ्गनन्दिनी गम्भीरा गहना गुह्या योनिर्लिङ्गार्धधारिणी शेषवासिकसंसेव्या चपला वरवर्णिनी कारुण्याकारसम्पत्तिः केलकृन्मन्त्रकीलिका शक्तिबीजात्मिका सर्वमन्त्रेष्टाक्षयकामना अक्षयकामना आग्नेयी पार्थिवा आप्या वायव्या व्योमकेतना सत्यज्ञानात्मिकानन्दा ब्राह्मी ब्रह्मसनातने अविद्या वासना माया प्रकृतिः सर्वमोहिनी शक्तिर्धारणशक्तिश्च चिदशक्तियोगिनी अविद्या वासना माया प्रकृतिः सर्वमोहिनी शक्तिर्धारणशक्तिश्च चिदशक्तियोगिनी। ॐ श्री महालक्ष्मी देव्यै नमः। वक्त्रारुणा महामाया मरीचिर्मदमर्दिनी विराट् स्वाहा स्वधा शुद्धा निरूपास्ति सुभक्तिका निरूपिता द्वयी विद्या नित्या नित्यस्वरूपिणी वैराजमार्गसञ्चारा सर्वसत्पथदर्शिनी जालन्धरे मृडानी च भवानी भवभञ्जनी त्रैकालिकज्ञानतन्तुस्त्रिकालज्ञानदायिनी नादातीता स्मृतिः प्रज्ञा धात्री रूपा त्रिपुष्करा पराजिता विधानज्ञा विशेषितगुणात्मिका हिरण्यकेशिनी हेम ब्रह्मसूत्रविचक्षण असंख्येयपदार्थान्तस्वरव्यञ्जनवैखरी मधुजिह्वा मधुमती मधुमासो दया मधुः माधवी च महाभागा मेघगम्भीरनिस्वना ब्रह्मविष्णुमहेशादिज्ञातव्यार्धविशेषगा नाभवह्निशिखाकारा ललाटे चन्द्रसन्निभा नाभवह्निशिखाकारा ललाटे चन्द्रसन्निभा भ्रूमध्ये भास्कराकारा सर्वतारा कुर्तिर्हृदि कुर्तिकादिभरण्यन्तनक्षत्रेष्ट्यर्चितोदया ग्रहविद्यात्मिका ज्योतिर्ज्योतिर्विन्मतिजीविका ब्रह्माण्डगर्भिणी बाला सत्त्वावरणदेवता वैराजोत्तमसाम्राज्या कुमारकुशलोदया बगड़ा भ्रमराम्बा च शिवदूती शिवात्मिका मेरुविन्ध्यादिसंस्थाना काश्मीरपुरवासिनी योगनिद्रा महानिद्रा विनिद्रा राक्षसाश्रिता सुवर्णदा महागंगा पंचाख्या पंचसंहतिः सुप्रजाता सुवीरा च सुपोषा सुपतिः शिवा सुगृहा रक्तबीजान्ता हतकन्दर्पजीविका समुद्रव्योममध्यस्था समबिन्दुसमाश्रया सौभाग्यरसजीवातुः सारासारविवेकदृक् त्रिवल्यादिसुपुष्टाङ्गा भारती भरताश्रिता नादब्रह्ममयी विद्या ज्ञानब्रह्ममयी परा ब्रह्मनाडे निरुक्तिश्च ब्रह्मकैवल्यसाधना कालकेयमहोदारवीर्यविक्रमरूपिणी बडभाग्निशिखावक्त्रा महाकबलदर्पणा महाभूता महादर्पा महासारा महाक्रतुः पंचभूतमहाग्रासा पंचभूताधिदेवता। ॐ श्री महालक्ष्मी देव्यै नमः। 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 सर्वप्रमाणा सम्पत्तिः सर्वरोगप्रतिक्रिया ब्रह्माण्डान्तर्बहिर्व्याप्ता विष्णुवक्षो विभूषिणे शाङ्करे विधिवक्त्रस्था प्रवरावरहेतुकी हेममाला शिखामाला त्रिशिखा पञ्चलोचना। ॐ श्री महालक्ष्मी देव्यै नमः। सर्वागम सदाचार मर्यादा यातु भञ्जने पुण्यश्लोकप्रबन्धाढ्या सर्वान्तर्यामि रूपिणे सामगान समाराध्या श्रोतृकर्णरसायन जीवलोकैकजीवातुर्भद्रोदारविलोकन तडित्कोटलसत्कान्तिस्तरुणे हरिसुन्दरी मीननेत्रा जसेन्द्राक्षी विशालाक्षी सुमङ्गला सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता देहहृद्दीपिका दीप्तिर्जिह्वपापप्रणाशिने अर्धचन्द्रोल्लसन्द्रष्ट्रा यज्ञवाटी विलासिनी महादुर्गा महोत्साह महादेव बलोदया। ॐ श्री महालक्ष्मी देव्यै नमः। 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 डाकिनेड्या शाकिनेड्या साकिनेड्या समस्तजुटु निरङ्कुशा नागवन्द्या षडाधाराधिदेवता भुवनज्ञानिनिःश्रेणे भुवनाकारवल्लरी शाश्वते शाश्वताकारा लोकानुग्रहकारिणे सारसे मानसे हंसे हंसलोकप्रदायिने चिन्मुद्रालङ्कृतकरा कोटिसूर्यसमप्रभा सुखप्राणिशिरोरेखा सददृष्टप्रदायिने सर्वसाङ्कर्यदोषघ्ने ग्रहोपद्रवनाशिने क्षुद्रजन्तुभयघ्ने च विषरोगादिभञ्जने सदा शान्ता सदा शुद्धा गृहच्छिद्रनिवारिणे करिदोषप्रशमने कोलाहलपुरस्थिता गौरी लाक्षणके मुख्या जघन्या कृतिवर्जिता मायाविद्या मूलभूता वासवी विष्णुचेतना वादिनी वसुरूपा च वसुरत्नपरिच्छदा छान्दसी चन्द्रहृदया मन्त्रस्वच्छन्दभैरवी वनमाला वैजयन्ती पञ्चदिव्यायुधात्मिका पीताम्बरमये चञ्चत्कौस्तुभा हरिकामिनी नित्या तथ्या रमा रामा रमणे मृत्युभञ्जने ज्येष्ठा काष्ठा धनिष्ठान्ता शराङ्गी निर्गुणप्रिया मैत्रेयी मित्रबिन्दा च शेषशेषकलाजया वाराणसी वासलभ्याचार्या वर्तजनस्तुता जगदुत्पत्तिसंस्थानसंहारत्रयकारणं त्वमम्ब विष्णुसर्वस्वं नमस्तेऽस्तु महेश्वरी नमस्ते सर्वलोकानां जनन्यै पुण्यमूर्तये सिद्धलक्ष्मीर्महाकाली महालक्ष्मी सरस्वती सद्यो जातादिपञ्चाग्निरूपा पञ्चकपञ्चका यन्त्रलक्ष्मीर्भवत्यादिराद्याद्येते नमो नमः। सृष्ट्यादिकारणाकारवितते दोषवर्जिते जगल्लक्ष्मीर्जगन्मातर्विष्णुपत्रे नमोऽस्तु ते। नवकोटिमहाशक्तिसमुपास्य पदाम्बुज कनत्सौवर्णरत्नाढ्य सर्वाभरणभूषिते अनन्तनित्यमहिषी प्रपञ्चेश्वरनायके जगल्लक्ष्मीर्जगन्मातर्विष्णुपत्नि नमोऽस्तु ते। नवकोटिमहाशक्तिसमुपास्य पदाम्बुजे। कनत्सौवर्णरत्नाढ्य सर्वाभरणभूषिते अनन्तनित्यमहिषी प्रपञ्चेश्वरनायके। अत्युच्छ्रितपदान्तस्थे परमं व्योमनायिके नाकपृष्ठगताराध्ये विष्णुलोकविलासिने। वैकुण्ठराजमहिषी श्रीरङ्गनगराश्रिते रङ्गनायके भूपुत्रे कृष्णे वरदवल्लभे। कोटिब्रह्मादिसंसेव्ये कोटिरुद्रादिकीर्तिते मातुलुङ्गमयं खेटं सवर्णचषकं तथा पद्मद्वयं पूर्णकुम्भं केरं च वरदाभये पाशमं कुशकं शङ्खं चक्रं शूलं कृपाणिकां। पाशमं कुशकं शङ्खं चक्रं शूलं कृपाणिकां। पाशमं कुशकं शङ्खं चक्रं शूलं कृपाणिकां। ॐ श्री महालक्ष्मी देव्यै नमः। धनुर्बाणौ चाक्षमालां जिन्मुद्रामपि बिभ्रति अष्टादशभुजे लक्ष्मी महाष्टादशपीठके। भूमिनीलादिसंसेव्ये स्वामिचित्तानुवर्तिने पद्मे पद्मालये पद्मे पूर्णकुम्भाभिषेचिते। पूर्णकुम्भाभिषेचिते। इन्दिरेन्दिराभाक्षे क्षीरसागरकन्यके भार्गवे त्वं स्वतन्त्रेच्छा वशीकृतजगत्पतिः। मङ्गलं मङ्गलानां त्वं देवतानां च देवता त्वमुत्तमोत्तमानां च त्वं श्रेयः परमामृतं। धनधान्याभिवृद्धिश्च सार्वभौमसुखोच्छ्रय आन्दोलिकादिसौभाग्यं मत्ते भाति महोदयः। धनधान्याभिवृद्धिश्च सार्वभौमसुखोच्छ्रय आन्दोलिकादिसौभाग्यं मत्ते भाति महोदयः। पुत्रपौत्राभिवृद्धिश्च विद्याभोगबलादिकम् आयुरारोग्यसम्पत्तिरष्टैश्वर्यं त्वमेव हि। पुत्रपौत्राभिवृद्धिश्च विद्याभोगबलाधिकम् आयुरारोग्यसम्पत्तिरष्टैश्वर्यं त्वमेव हि। परमेश विभूतिश्च सूक्ष्मात् सूक्ष्मतरा गतिः सदयापाङ्गसन्दत्त ब्रह्मेन्द्रादिपदस्थितिः। अव्याहतमहाभाग्यं त्वमेवाक्षोभ्यविक्रमः समन्वयस्य वेदानामविरोधस्त्वमेव हि। निःश्रेयसपदप्राप्तिसाधनं फलमेव च श्रीमन्त्रराजराज्ञी च श्रीविद्याक्षेमकारिणे। श्रीं बीजजपसन्तुष्टा अयं ह्रीं श्रीं बीजपालिका प्रपत्तिमार्गसुलभा विष्णुप्रथमकिं करे। क्लींकारार्धसवित्री च सौमङ्गल्याधिदेवता श्रीषोडशाक्षरे विद्या श्रीयन्त्रपुरवासिने। क्लींकारार्धसवित्री च सौमङ्गल्याधिदेवता श्रीषोडशाक्षरे विद्या श्रीयन्त्रपुरवासिने। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी महालक्ष्मी नारायण नमोऽस्तु ते। पुनः पुनर्नमस्तेस्तु साष्टाङ्गमयितुं पुनः। सनत्कुमारोवाच एवं स्तुता महालक्ष्मीर्ब्रह्मरुद्रादिभिः सुरैः नमद्भिरार्तैर्देवैश्च निस्सत्त्वैर्भोगवर्जितैः ज्येष्ठा दुष्टैश्च निःश्रीकैः संसारात् स्वपरायणैः विष्णुपत्नी ददौ तेषां दर्शनं दृष्टितर्पणम्। ॐ श्रीमहालक्ष्मीदेव्यै नमः। शरत्पूर्णेन्दुकोट्याभधवलापाङ्गवीक्षणैः सर्वान् सत्त्वसमाविष्टान् चक्रे हृष्टा वरं ददौ। सर्वान् सत्त्वसमाविष्टान् चक्रे हृष्टा वरं ददौ। महालक्ष्मीरुवाच। नाम्नां साष्टसहस्रं मे प्रमादाद्वापयः सकृत् कीर्तये तत्कुले सत्यं वसाम्याचन्द्रतारकं। किं पुनर्नियमाज्ञप्तोर्मदेकशरणस्य च मातृवत्सानुकम्पाहं पोषकैस्यामहर्निशं। मन्नाम स्मरतां लोके दुर्लभं नास्ति चिन्तितं मत्प्रसादेन सर्वेपि स्वस्वेष्टार्थमवाप्स्यथ। लुप्तवैष्णवधर्मस्य मद्व्रते स्वभकीर्णिनः भक्तिप्रपत्तिहीनस्य वन्द्यो नाम्नां स्तवोऽपि मे। तस्मादवश्यं तैर्दोषैर्विहीनः पापवर्जितैः जपेत् साष्टसहस्रं मे नाम्नां प्रत्यहमादरादौ। साक्षादलक्ष्मीपुत्रोऽपि दुर्भाग्योऽप्यलसोऽपि वा अप्रयत्नोऽपि मूढोऽपि विकलः पतितोऽपि च अवश्यं प्राप्नुयाद् भाग्यं मत्प्रसादेन केवलं स्पृहेयमचिराद्देव वरदानाय जापिनः। ददामि सर्वमिष्टार्थं लक्ष्मीति स्मरतां ध्रुवं। सनत्कुमारवाच। इत्युक्त्वान्तर्दधे लक्ष्मीर्वैष्णवी भगवत्कला इष्टापूर्तं च सुकृतं भागधेयं च चिन्तितं। स्वं स्वं स्थानं च भोगं च विजयं लेभिरे सुराः तदेतत् प्रवदाम्यद्य लक्ष्मीनामसहस्रकं। योगिनः पठत क्षिप्रं चिन्तितार्थानवाप्स्यथ। गार्ग्य उवाच। सनत्कुमारो योगेन्द्र इत्युक्त्वा स दयानिधिः अनुगृह्य ययौ क्षिप्रं तांश्च द्वादश योगिनः। तस्मादेतद्रहस्यं च गोप्यं जप्यं प्रयत्नतः अष्टम्यां च चतुर्दश्यां नवम्यां भृगुवासरे पौर्णमास्यां ममायां च पर्वकाले विशेषतः जपेद्वा नित्यकार्येषु सर्वान् कामान् वाप्नुयात्। इति श्रीस्कन्दपुराणे सनत्कुमारसंहितायां श्रीलक्ष्मीसहस्रनामस्तोत्रं सम्पूर्णम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। नारायण नमोऽस्तु ते। नारायण नमोऽस्तु ते। इति श्रीलक्ष्मीसहस्रनामस्तोत्रं सम्पूर्णम्। सर्वे जनाः सुखिनो भवन्तु।